येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तुं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रारन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। आरम्भं कुर्मः। अस्माकं विषयः आसीत् यदा वयं ह्यः दृष्टवन्तः प्रियवशेवतः खच् इति सूत्रम् अस्माभिः ह्यः आरब्धम्। अनन्तरं तस्य प्रिय अनन्तरं वश इति तत्र उपपदमस्ति। तस्य प्रिय अनन्तरं वश इति प्रियवश इत्येतयोः कर्मणोः उपपदयोः वदेः धातोः खच् प्रत्ययः भवति इति विषयं पठितवन्तः। तदनुसारेण प्रियं वदति इति प्रियं वदः, वशं वदति इति वशं वदः इति उदाहरणद्वयमपि अस्माभिः ह्यः दृष्टं। तावत्पर्यन्तं ह्यः अस्माकं वर्गः जातः। तदनन्तरम् अग्रे इदानीं तत्र एकं वार्तिकमस्ति। वार्तिकम् एवमस्ति, तत्र गमेः सुपिवाच्यः इति अस्ति। असप्ञार्थमिदं मिदं गमो हस्ति इति प्रयोगः। तत्र उदाहरणं गमेः सुपिवाच्यः इति वार्तिकमस्ति। तत्र पश्यामः, मनोरमाकारः तत्र किं वदति, खच् इति शेषः इति उक्तं। खच् प्रत्ययविधायकं वार्तिकं। कुत्र खच् प्रत्ययः विधीयते? तत्र सुप् सुपि उपपदे, तदेव सुपि इति उक्तं। सुबन्ते उपपदे सुपि उपपदे तत्र किं भवति? गमधातोः, सुबन्ते उपपदे गमधातोः खच् प्रत्ययः भवति इति वार्तिकस्य अर्थः। सुपि गमेः खच् वाच्यः इति तत्र पठनीयं। गमेः सुपि वाच्यः इत्युक्ते सुबन्ते उपपदे गमधातोः खच् प्रत्ययः वाच्यः, खच् प्रत्ययः भवति इति अस्ति। तत्र एवमपि अस्ति, असप्ञार्थमिदम् इत्यपि उक्तं। सप्ञार्थे एतत् न भवति, असप्ञार्थकमिदम् इत्यपि उक्तं। तत्र संज्ञाविषयः नास्ति अत्र। यदि कस्यचित् संज्ञा भवति तथा एवं न भवति। एतद् असप्ञार्थमिदम् इति तस्य व्याख्या अपि दत्ता अस्ति। तर्हि अग्रे पश्यामः, तस्य उदाहरणमस्ति मितं गमो हस्ति इति। कोऽपि वा सुबन्तपदं तत्र चलति। तत्र एतेनैव करणीयमिति नास्ति। सुपि इति जनरलि अस्ति, सामान्यमस्ति। सामान्यमस्ति इति कृत्वा सुबन्ते उपपदे इति अस्ति तस्य आशयः। तर्हि तत्र पश्यामः, सुपि उपपदे गमेः खच् वाच्यः, खच् इति प्रत्ययः। मितं गच्छति, मितं गच्छति इति मितं गमः हस्तिपर्यायवाची शब्दः। मितं गमः इति, मितं गमः इति तत्र हस्ति इत्यर्थः, अजातिवाचकः। मितं गमः इति अस्ति। मितं गच्छति, हस्तिम् अन्तं गच्छति, तेन कारणेन किञ्चित् अधिकं न चलति इति वदति। मितं गच्छति इति, तद् हस्ति तु वस्तुतः बहु चलति। एतत् किमर्थं लिखितमेवम् इति अहं न जानामि। मितं गमः हस्ति इति अस्ति, मितं गच्छति इति अल्पं गच्छति इत्यर्थे अस्ति। तत्र प्रक्रिया तु सामान्यं। तत्र किमस्ति, मित अम् इति भवति, गम खच् इति भवति। मित अम् गम खच् इति भवति। ह्यः दृष्टप्रक्रिया इवैव भवति। मित इति भवति, मित अम्, मित अम् अनन्तरं किमस्ति, मित अम् अनन्तरं गम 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 अ प्रत्ययः अस्ति, खच् प्रत्ययः। प्रत्ययः खच् प्रत्ययः, खकारः इति भवति, चकारः इति भवति।
अवशिष्यते किम् अकारः मित अम गम अ इति तत्र स्थितिः गमेः सुपिवाच्यः इति गमेः सुपिवाच्यः इति वार्तिकेन तत्र खच् प्रत्ययस्य अनुबन्धलोपे अकारः अवशिष्यते तर्हि तत्र पुनः किं भवति अकारः अवशिष्यते चेत् गम अ गम इति भवति मित यदा गम अ इति भवति चेत् अत्र ङस् प्रत्ययः भवति ङस् प्रत्ययः भूत्वा वारं वारम् अहं वदामि तद् कर्तृकर्मणोः कृति इति सूत्रं सर्वदा स्मरन्तु कृत् प्रत्यये परे कर्तृकर्मणोः तत्र षष्ठी भवति तदाधारेण ङस् प्रत्ययः भवति मित ङस् गम इति भवति सुबो धातु प्रातिपदिके तत्र समासः भवति उपपदसमासः भवति अनन्तरं सुबो धातु प्रातिपदिकयोः इति तत्र प्रत्ययस्य लोपः भवति प्रत्ययस्य लोपः अपि भवति चेत् एवं तिष्ठति मित गम इति तिष्ठति तदा अकारान्त अरुद्विषदजन्तस्य मुम् इति स्मरतु अरुद्विषदजन्तस्य मुम् इति सूत्रेण अत्र सर्वत्र मुमागमः तु अस्ति एव मित अनन्तरं म अनन्तरं गम इति भवति एवं भवति मित म गम इदानीं मकारस्य अनुस्वारः भवति मोनुस्वारः इति सूत्रेण अनुस्वारस्य ययि परसवर्णः भवति तर्हि तत्र मितङ्गमः इति मितङ्गमः इति भवति तत्र मित अनन्तरं तत्र पुनः कः वर्णः भवति ङकारः भवति मितङ्गमः इति भवति पश्यतु मितङ्गम इति तत्र भवति तस्मात् सुप्रत्यये रुक्ते विसर्गे मितङ्गमः इति रूपं भवति मितङ्गमः इति तस्य उदाहरणं गमेः सुपि वाच्यः इति वार्तिकं तस्य एवम् उदाहरणं भवति तदुक्त्वा मितङ्गमो अस्ति इति अग्रिममेकं वार्तिकमस्ति तत्र इतोपि एकं वार्तिकमस्ति विहायसा विह इति वाच्यम् इति अस्ति विहायसो इति अस्ति विहायसो इति अस्ति तत्र विहायसो विह इति वाच्यम् इति वार्तिकं विहायसः विह इति वाच्यम् इति वार्तिकमस्ति तत्र पश्यतु अत्र विहायसो विह इति वाच्यम् इति वार्तिकं तत्र एतत् अस्ति विहायसो विह इति वाच्यम् अर्थः कः वार्तिकस्य वार्तिकार्थः कः अस्ति इत्युक्ते विहायस इति शब्दः विहायस इति शब्दात् किं भवति विहायस इत्यस्य शब्दस्य स्थाने किं भवति विह इति आदेशः भवति विह इति आदेशः भवति विह इति आदेशः भवति कस्य स्थाने विहायस इति शब्दस्य स्थानं विहायस इत्युक्ते आकाशः विहायस इति आकाशः तर्हि विहायस इति शब्दस्य स्थाने किं भवति विह इति आदेशः भवति इति एतस्य वार्तिकस्य अर्थः विहायसः विह इति वाच्यम् विहायसो विह इति वाच्यम् इति वार्तिकम् तदनन्तरं तेन सह मिलित्वा इतोपि एकं वार्तिकमस्ति खच्च डिद्वा वाच्यः एक अतिदेशवार्तिकमस्ति अतिदेशं करोति कस्य अतिदेशं करोति खच्च तत्र गमधातोः विहित खच् प्रत्ययः अस्ति तस्य विकल्पेन किं भवति डिद्वद्भावः भवति डित् इति तस्य गणना करणीया मूलतः प्रत्ययः कः खच् गमधातोः खच् प्रत्ययः खित् अस्ति अनन्तरं चकारः भित् अस्ति परन्तु इदानीं किं वदति तं प्रत्ययं कथमिव करणीयं कथमिव चिन्तनीयं डित्तिव डकारः इत् भवति तथा अतिदेशः क्रियते अतिदेशः इत्युच्यते डिद्वद्भावः अत्र डिद्वद्भावः इत्युक्ते तत् खित् अस्ति चेदपि तत् कथं तत् द्रष्टव्यं डिद्वत्
डित् प्रत्ययः इव डकारः इत् अभवत् इव तस्य गणना करणीया। डिद्वत् डिद्वत् वाच्यः इति अस्ति, डिद्वा वाच्यः इति। खच्च डिद्वा वाच्यः। तत्र पश्यतु, तत्र गमश्च वक्षमा तत्र नास्ति मनोरमायां तथा किमपि तस्मिन् विषये अधिकविवरणं दत्तं नास्ति। अस्तु न, तत्र केवलम् एतदस्ति, प्रकृते विहायस शब्दस्य प्रकृतेः विहायस शब्दस्य किं विहादेशः वाच्यः स च खच् डिद्वा वाच्यः इत्यर्थः। अर्थात् विहायस शब्दः, तस्मात् विह आदेशः वाच्यः, अनन्तरं तत्र यः खच् प्रत्ययः भवति तस्य खच् प्रत्ययस्य कीदृशभावः, डिद्वद्भावः अपि वाच्यः इति वार्तिकस्य अर्थः मनोरमायां दत्तः अस्ति। एतावत् द्रष्टव्यमस्ति। तर्हि विषयद्वयमत्र आगतं। विहायस शब्दस्य विह इति आदेशः भवति, तस्मिन् स्थाने यः तस्मात् परस्य यः खच् प्रत्ययः भवति तस्य डिद्वद्भावः अपि भवति, डित् इव। डित् इति करोति चेत् तत्र टिलोपः भवति। डित् इति अस्ति चेत् टेः इति सूत्रेण तत्र पुनः तत्र टिलोपः भवति, तदर्थमेव डिद्वद्भावः विहितः अस्ति। टिलोपार्थं डिद्वद्भावः, अन्यथा प्रयोजनं ज्ञातव्यं। किमर्थं डिद्वद्भावः? डिद्वद्भावस्य प्रयोजनं तत्र किमस्ति, तत्र टिलोपार्थं तत्र एतस्य लाभः इति। उदाहरणं दत्तमस्ति, उदाहरणमस्ति वैकल्पिकमस्ति खलु, तत्र विहायसः विह इति आदेशः वैकल्पिकः, तेन कारणेन तत्र विहङ्गमः इत्यपि रूपमस्ति, विहङ्गः इत्यपि रूपमस्ति। विहङ्गमः इत्यपि रूपं भवति, विहङ्गः इत्यपि रूपं भवति। तत्र तत्र वैकल्पिक डित् अस्ति। विहादेशः नित्यः, परन्तु कच् प्रत्ययस्य डिद्वद्भावः तु वैकल्पिकः, तेन कारणेन तत्र रूपद्वयं भवति। विहङ्गः तत्र अनन्तरं विहङ्गमः इति रूपद्वयं तत्र तत्र भवति। पश्यामः, वयम् उदाहरणं पश्यामः। तत्र पश्यतु, विहायसा गच्छति, विहायसा गच्छति, विहायसा गच्छति इति किमस्ति, विग्रहवाक्यमस्ति, लौकिकविग्रहवाक्यमस्ति। विहायसा गच्छति इति लौकिकः विग्रहः। अलौकिकः विग्रहः कथं भवति, तत्र विहायस इति भवति, विहायस इति भवति। विहायसा गच्छति इति तृतीया, विहायसा गच्छति इति तृतीया, तेन कारणेन टाप् प्रत्ययः। धातुः अस्ति गम, गम धातु। तदनन्तरं गम धातोः तत्र अनेन वार्तिकेन तत्र पूर्वम् उक्तमस्ति, किम् उक्तमस्ति, तत्र वार्तिकमस्ति गमेः सुपिवाच्यः, गमेः सुपिवाच्यः इति वार्तिकेन तत्र किं भवति, गमेः सुपिवाच्यः इति वार्तिकेन खच् प्रत्ययः भवति। खच् प्रत्यये खकारस्य इत्संज्ञालोपः, चकारस्य च इत्संज्ञालोपः, अकारः भवति, अकारः भवति। तर्हि विहायस टा गम अ इति अलौकिकः विग्रहः, इति अलौकिकविग्रहः। तत्र किं भवति, तत्र गम अ गम भवति, अनन्तरम् इदानीं तत्र पूर्वसूत्रेण विहायसो विह इति वाच्यम् इति वार्तिकेन विहायस इत्यस्य स्थाने तत्र किं भवति, विह इति आदेशः भवति, विह इति आदेशः भवति। अनन्तरं गम, गम धातु अनन्तरम् अ इति प्रत्ययः इति भवति तत्र। इदानीं किम् उक्तं, खच्च डिद्वद्वा वक्तव्यम् इति उक्तं। तर्हि तत्र किं भवति, एतस्य अकारस्य खच् प्रत्ययस्य डिद्वद्भावः, अच् प्रत्ययस्य डिद्वद्भावः भवति चेत् किं भवति, गम धातोः टेः
इति टि टि तस्य लोपः भवति, टि भागस्य लोपः भवति। टि भागः नाम गमधातोः टि भागः नाम अम्, गम् इति अस्ति खलु, गम इति अस्ति, तर्हि अचो अन्त्यादि टि, तर्हि अन्तिम अकारः मकारः एतयोः द्वयोः लोपः भवति। तर्हि किं भवति? विह इति भवति, ग इति भवति, अ इति भवति। पश्यतु, एवं रूपं भवति, एवं प्रातिपदिकं भवति। तर्हि मिलित्वा इदानीं वि ह विह ग अ ग, तस्मात् सुप्रत्ययः, सुप्रत्यये तत्र ऋत्वे विसर्गे विहगः इति रूपं भवति। पक्षी इत्यर्थः। विहगः नाम पक्षी, पक्षी वा तादृश विहायस्थः गच्छति तत्सर्वं विहगः इति एकं रूपम् अभवत्। कारणम् एतद् वैकल्पिकं डित्वं, वैकल्पिकं डित्वं, वैकल्पिकं डित्वम् इति कृत्वा तत्र किं भवति? तत्र टिलोपः वैकल्पिकः। यदि डिद्वद्भावपक्षे नास्ति, डित् नास्ति चेत् किं भवति? विह गम अ, विह गम इति भवति, टिलोपः न भवति, विह गम इति भवति। विह गम इति स्थिते तत्र किं भवति? तत्र मुमागमः भवति। मुमागमः भूत्वा तत्र पूर्वमपि, क्षम्यताम् एकम्, अत्र अहं तद् वक्तुं विस्मृतवान्। अत्रापि मुमागमः अस्ति, अत्रापि मुमागमः अस्ति। विहमः, विहङ्गः इति अस्ति खलु, विहङ्गः इति अस्ति, एवं मुमागमः अपि अस्ति। अत्र ङकारः भवति, अनुस्वारः, एतत् सर्वं पूर्वोक्तप्रकारेण एवं भवति। विहङ्ग, अत्रापि एवं भवति, तत्र एवं भवति। विहङ्गम इति भवति न, विहङ्गम इति भवति, विहङ्ग इति भवति, विहङ्ग इति तत्र रूपं भवति। मुमागमः विहङ्गासु विहङ्गः इति भवति, विहङ्ग एवं रूपं भवति। एवं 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 प्रथमा एकवचने रूपं विहङ्ग। यदि यदि अपरत्र अन्यत्र चेत् किं भवति? यदि यदि डिद्वद्भावः यदि नास्ति, डिद्वद्भावः यदि नास्ति तर्हि तत्र किं भवति? विहङ्गमः इति भवति, अर्थात् तत्र टिलोपः न भवति। तत्र एकवारं तदपि पश्यामः। विह, विह म अनन्तरं ग म एवं भवति, विहङ्गम इति भवति। मिलित्वा विह, विह अनन्तरं ङ अनन्तरं ग अनन्तरं म, विहङ्गम इति, विहङ्गम इति प्रातिपदिकं भवति। विहङ्गम इति प्रातिपदिकात् सुप्रत्ययऋत्वे विसर्गे विहङ्गमः इति रूपं भवति। तर्हि विहङ्गः इत्यपि रूपमस्ति, विहङ्गमः इत्यपि रूपमस्ति इति रूपद्वयं तत्र एतस्मिन् विषये उक्तमस्ति। तर्हि एतावदुक्त्वा पुनः वयम् अग्रे गच्छामः। भुजङ्गः, भुजङ्गमः इति अपरमपि एकम् उदाहरणं दत्तमस्ति, तदपि भवन्तः पश्यन्तु। भुजङ्गः, भुजङ्गमः इति तत्र एकमस्ति। भुजङ्गः अथवा भुजङ्गमः सर्पः इत्यर्थः। भुजङ्गः भुजाभ्यां, भुजैः गच्छति इति वा भुजाभ्यां गच्छति इति, भुजैः गच्छति इति तत्र विग्रहः सर्पः इत्यर्थः। यदा यदा तत्र तथा प्रयोगः भुजङ्गः, भुजङ्गमः इति प्रयोगः। भुजङ्गप्रयातम् इति भवन्तः श्रुतवन्तः, एकवृत्तस्य नाम अस्ति भुजङ्गप्रयातम् इति। तर्हि तत्र भुजङ्ग इति शब्दः तर्हि तत्र पश्यामः वयं किमस्ति तत्र उदाहरणं। तत्र भुजङ्गस्य कथं भवति? भुजैः गच्छति इति भवति, भुजैः गच्छति इति भवति। तत्र केवलम् अलौकिकविग्रहं पश्यामः वयं। लौकिकविग्रहं तु मया उक्तं। किमस्ति? भुजैः, भुजैः गच्छति इति भुजङ्गमः। अलौकिकविग्रहं पश्यामः। भुज,
भुज अनन्तरं भुजैः इति बहुवचनं तर्हि भिस् इति प्रत्ययः तृतीया बहुवचनं भिस् इति प्रत्ययः ताभ्यां भिस् इति भिस् प्रत्ययः तदनन्तरं पुनः गम धातु खच् प्रत्ययः एवं अलौकिक विग्रहः अन्य सर्वं यथा पूर्वं यदा तत्रापि पक्षद्वयं भवति तत्र यदा तत्र भुजङ्गः इति भवति तत्र भुजङ्गः इत्यपि भवति तत्र खच्च डिद्वा वाच्यः इति सुपेः गमेः सुपिवाच्यः इति खच् प्रत्ययः तस्य खच् प्रत्ययस्य खच् खच् च डिद्वा वक्तव्यः इति डिद्वद्भावः तदनन्तरं पुनः टीलोपः टिलोपः भवति चेत् भुजङ्गः इति रूपं भवति टिलोपभावपक्षे भुजङ्गमः इति रूपं भवति यदा पूर्वोक्तप्रकारेण यदा विहङ्गः विहङ्गमः मध्ये यः प्रक्रिया अस्ति सा प्रक्रिया अत्रापि भवति इति तत्र विशेषतया तत्र प्रतिपादनस्य आवश्यकता नास्ति भुजङ्गः भुजङ्गमः इत्युक्त्वा इदानीं वयम् अग्रिमसूत्रं प्रति गच्छामः द्विषत्परयोः तापेः इति सूत्रं तत्र द्विषत्परयोः तापेः द्विषत्परयोस्तापेः इति पदम् इति सूत्रं द्विषत्परयोः तत्र एवमस्ति पदद्वयं द्विषत्परयोः इति एकं पदं तापेः इति अपरं पदं द्विषत्परयोः इति सप्तमी द्विवचनं द्विषच्च परश्च द्विषत्परौ द्विषच्च परश्च द्विषत्परौ इति तत्र विग्रहवाक्यं तयोः इति द्विषत्परयोः इति इतरेतर योगद्वन्द्वः द्विषत्परयोः इति सप्तम्यन्तं पदं तापेः इति पञ्चम्यन्तं पदं तत्र एवमस्ति यथा पूर्वम् अनुवृत्तिः भवति खच् प्रत्ययविधायकं सूत्रं खच् प्रत्ययः कर्मणि अनुपसर्गे सुपि कृत् एतत् सर्वम् अनुवर्तते यथा पूर्वं तत्र प्रत्ययः परस्य आद्युदात्तस्य धातोः इति अधिकारः सुपन्त तत्र द्विषत्परयोः कर्मणोः उपपतयोः द्विषत्परयोः कर्मणोः उपपदयोः तापेः धातोः खच् प्रत्ययः भवति तत्र तप दाहे इति चुरादिगण पठित धातु तत्र भुवादि अपि अस्ति उभयोरपि ग्रहणमस्ति अत्र इति काशिकाकारः तपदाहे चुरादि इति अनन्तरं तपसन्तापे भुवादि इति उभयमपि द्वयोरपि ग्रहणमस्ति अत्र तपेः इति तापेः इत्यनेन तर्हि सुबन्ध द्विषत् अथवा पर एतयोः कर्मणोः उपपतयोः किं भवति ण्यन्त तापेः इति उक्तं ण्यन्त धातोः खच् प्रत्ययः भवति इति तत्र अस्ति तापेः इति परन्तु एतस्य सिद्धान्तकौमुद्यां तु तथा किमपि नास्ति खच् स्यात् इति उक्तमस्ति मनोरमायां तु मुमागमः उक्तः परन्तु तत्रापि अधिकविवरणं दत्तं नास्ति तत्र एवमस्ति काशिकाकारस्य मतं स्वीकुर्मः काशिकाकारः तु वदति उभयोरपि अत्र ग्रहणमस्ति इति अर्थात् निचन्दस्यापि ग्रहणमस्ति भुवादौ तु अण्यन्तस्यापि अत्र ग्रहणमस्ति इति काशिकाकारस्य मतं द्वयोरपि धातोः ग्रहणमस्ति चुरादिगणे यद् ण्यन्त धातुः अस्ति तस्यापि भवति एतस्यापि भवति इति अस्ति पश्यामः तत्र एवम् उदाहरणमस्ति तथा इतोपि एकं सूत्रमस्ति तदनन्तरं पुनः तस्य उदाहरणं करिष्यति अत्र पश्यतु अत्र
पश्यतु द्विषत्परयोः इति खच् स्यात् इति उक्तम्। तदनन्तरं खचि ह्रस्वः इति इतोपि एकम् आनुषङ्गिकं सूत्रमस्ति, षष्ठाध्यायस्य सूत्रमस्ति। सूत्रसङ्ख्यां पश्यतु, षष्ठाध्यायः चतुर्थपादः, तत्र चतुर्नवतितमं सूत्रमस्ति, तद् खचि ह्रस्वः इति सूत्रमस्ति। खचि ह्रस्वः तत्र पश्यामः, वयम् एकवारं तं सूत्रं पश्यामः। अत्र खचि ह्रस्वः इति सूत्रमस्ति, द्विपदं सूत्रमस्ति। तत्र किं किम् अस्ति? खचि इति अस्ति, ह्रस्वः इति अपि अस्ति। खचि ह्रस्वः, खचि इति सप्तमी एकवचनं, खचि इति सप्तमी एकवचनं, ह्रस्वः इति प्रथमा एकवचनं, ह्रस्वविधायकं सूत्रम्। सूत्रम् अस्ति षष्ठे अध्याये चतुर्थपादे। तत्र किमस्ति? नौ इति अस्ति, अनुवृत्ति। नौ नौ इति अनुवर्तते। नौ अनुवर्तते चेत् तत्र किमस्ति? तत्र खच् परे नौ परतः, खच् परे नौ परतः ह्रस्वः भवति इति तत्र उपधाय। खच् परग नी परे, खच् परग नी परे तत्र किं भवति? उपधायाः ह्रस्वः भवति इति अस्ति। उपधायाः ह्रस्वविधायकं भवति, उपधा ह्रस्वः, अर्थात् खच् परे नौ परतः, खच् परे नौ परतः इति। खच् प्रत्ययः परे भवति, अनन्तरं पुनः णि प्रत्ययः अपि परे भवति। तर्हि तत्र किं भवति? उपधायाः ह्रस्वः भवति इति। तापः इति भवति, ताप इति यद् भवति तत् तप इति भवति, ताप इति भवति। ताप इत्यस्य स्थाने तप इति भवति, उपधायाः ह्रस्वः भवति। ताप इत्यत्र उपधायाः दीर्घः अस्ति, ताप इत्यत्र, तस्मिन् स्थाने ह्रस्वः भवति, तर्हि तप इति भवति। तत्र यः यः द्विषति तं खेदयति, तस्य सन्तापं करोति इत्यर्थे द्विषन्तं तापयति, द्विषन्तं तापयति इत्यर्थे द्विषन्तपः इति तत्र प्रयोगः। द्विषन्तपः, द्विषन्तपः इत्युक्ते कः अर्थः? द्विषन्तं तापयति, द्विषन्तं तापयति इति तस्य अर्थः। द्विषन्तं तापयति इति तत्र द्विषन्तमिति द्विषधातु, द्विषधातु द्विष अप्रीतौ इति धातु, द्विषधातु द्विष अप्रीतौ इति धातोः शत्रुप्रत्ययान्तः शब्दः अस्ति द्विषत्, द्विषत्। तस्य पुल्लिङ्गे द्वितीय एकवचने द्विषन्तम् इति प्रयोगः। द्विषन्तम् इति द्वेष करने वाला, द्विषन्तम् इति। तं सन्तापयति इत्यर्थे द्विषन्तं, द्विषन्तं तापयति इति द्विषन्तपः इति प्रयोगः, इति द्विषन्तपः इति प्रयोगः। तत्र एवमस्ति। पश्यामः, वयम् अलौकिकविग्रहं पश्यामः। सूत्रार्थः स्पष्टः जातः, सूत्रार्थः स्पष्टः। अलौकिकविग्रहं दृष्ट्वा ततः वयम् अग्रे तस्य प्रक्रियां पश्यामः। तत्र पश्यतु, द्विषन्तं, द्विषन्तम् इति उक्तं मया, द्विषत् इति भवति। तत्र तत्र द्विषत् इति द्विषत्, द्विषत् इति प्रातिपदिकं भवति, द्विषत् प्रातिपदिकं, द्विषन्तम् इति अस्ति। द्विष, द्विष, द्विष अम्म, द्विष अम्म, अनन्तरं ताप, तापधातु अस्ति, तप, तपधातु, तपधातु वयम् इतः पूर्वं दृष्टवन्तः इति मन्ये। एकवारं पश्यामः, पश्यतु। तप इति धातु, तपसन्तापे इति अस्ति, तत्र तप दाहे इति चुरादि उभयत्रापि अस्ति, दिवादिगणे अपि अस्ति। पश्यतु, अत्र तापयति इति, तत्र तपदाहे इति तापयति इत्यादि रूपाणि भवन्ति। तत्र तापयति, तापयतः, तापयन्ति इत्यादि तत्र रूपाणि भवन्ति। तपति, तपतः, तपन्ति इति भवति। इतः पूर्वमपि
वयम् एतद् दृष्टवन्तः निजभावपक्षे परस्मैपदस्य प्रत्ययाः एव विधीयन्ते इति अपि उक्तम्। अहं पश्यामि एतत् एष धातुः अस्माभिः चर्चितः धातुः पूर्वं। तर्हि धातुः अस्ति तप्। तप् इति धातु। तप् धातोः तथा तप् इति न भवति, ण्यन्त धातुः अस्ति। ण्यन्त धातुः स्वीकरणीयः अस्ति, तर्हि ताप् इति भवति। तापि ण्यन्त एवं भवति। तापि इति भवति। तत्र स्थापयति इति अस्ति खलु। तत्र तप् धातु निच् प्रत्ययान्त तापि इति भवति। तर्हि द्विषत् अं तापि अनन्तरं किं भवति, निच् प्रत्ययान्तः शब्दः। तदनन्तरम् अनेन वार्तिके तत्र अनेन सूत्रेण द्विषत् परयोस्तापेः इति सूत्रेण तत्र खच् प्रत्ययः एवं भवति। इति अलौकिकः विग्रहः। द्विषत् अं तापि खच् इति अलौकिकः विग्रहः। तर्हि इदानीं तत्र किं भवति, तापि अ इति भवति। द्विषत् वयमेवं कुर्मः, द्विशतम् इति तत्र तिष्ठतु, अन्य प्रक्रिया अनन्तरम् एतत् सेम् अस्ति। तापि अनन्तरम् अ इति अभवत्। तदनन्तरं किं भवति, अत्र तापि अ इति भवति चेत् तत्र निच् परे उपधाभूतस्य अकारस्य दीर्घस्य ह्रस्वः भवति। तदेव खचि ह्रस्वः इति अस्ति। उपधाभूतस्य खच् प्रत्यये परे तत्र किं भवति, ह्रस्वः भवति। नेरनिटि इति सूत्रेण तत्र इकारस्यापि लोपः भवति। नि प्रत्ययस्यापि लोपः भवति। तत्र नि इकारस्य लोपः भवति। अनन्तरं खचि ह्रस्वः इति सूत्रेण तत्र किं भवति, आकारस्य ह्रस्वः भवति। इदानीं वयं पठितवन्तः। किं सूत्रं, खचि ह्रस्वः इति सूत्रेण तत्र किं भवति, ह्रस्वः भवति। तर्हि ह्रस्वः अभवत्। अनन्तरं नि प्रत्ययस्य लोपः जातः, तप् अ इति भवति। अर्थात् इदानीं विषयद्वयं जातमत्र। नेरनिटि इति सूत्रेण नि प्रत्ययस्य इकारस्य लोपः जातः। तदनन्तरं पुनः किं जातम्, अपरं नाम तत्र खचि ह्रस्वः इति सूत्रेण उभधा ह्रस्वः जातः। ता इति उभधा तस्य ह्रस्वः भवति चेत् तप इति विषयद्वयं। तप अ। इदानीम् एवं प्रत्ययः भवति चेत् किं भवति, द्विषत् इदानीं ङस् प्रत्ययः भवति, षष्ठी भवति। तत्र पुनः षष्ठी भवति चेत् ङस् भवति। ङस् इति तप इति अलौकिकविग्रहः। पश्यतु, एवं प्रक्रिया भवति। तप इति भवति। उपपदसमासः भवति। तदा ङष् प्रत्ययस्य इत्संज्ञा लोपः भवति। तत्र किं भवति, इदानीं पश्यामः। तत्र इदानीं ङस् प्रत्ययस्य लोपः भवति, उपपदसमासः भवति अत्र। तर्हि द्विष ङस् प्रत्ययस्य लोपः। मुमागमः भवति। अरुद्विषत् अजन्तस्य मुम् इति मुमागमः भवति। द्विषत् इति शब्दः अस्ति। द्विषत् शब्दः अस्ति इति कृत्वा मुमागमः भवति। मिदजो अन्त्यात् परः इति तत्र अकारस्य द्विष इति अकार उत्तरं भवति। तत्र पुनः किं भवति, द्विष म अनन्तरं त एवं भवति। किञ्चित् भिन्नं लिखामि भवताम् अवगमनाय। एवं भवति, एवं स्थितिः भवति। अहं किञ्चित् कृत्वा तत्र म इति मुमागमः इति। तदनन्तरं तप
एवं भवति मुमागमः तप। इदानीं तत्र किं भवति मोनुस्वारः अनुस्वारस्य इ परसवर्णः इति कृत्वा तत्र किं भवति मकारस्य स्थाने नकारः भवति तर्हि एवं द्विष इति भवति तदनन्तरं न इति भवति तदनन्तरं त भवति अनन्तरं तप भवति राइट एवं भवति द्विष न तप इति भवति द्विष न तप इति स्थिते किं भवति अत्र संयोगः अस्ति नकारः तकारः द्वयोः संयोगः अस्ति अत्र एवमस्ति खलु संयोगः अस्ति तर्हि संयोगान्तस्य लोपः इति नियमानुसारं तत्र किं भवति संयोगान्तस्य लोपः इत्यनुसारं तत्र तकारस्य लोपः भवति तकारस्य लोपे सति तत्र किं भवति द्विष न तकारस्य लोपः जातः सर्वत्र तप इति अस्ति अहं तप इति आयाति तप इति अभवत् पश्यतु तप इति अभवत् द्विष न तप इति अस्ति द्विष न तप इति स्थिते द्विषन्तप इति भवति द्विषन्तप इति तत्र प्रातिपदिकं भवति तस्मात् सुप्रत्यये ऋत्वे विसर्गे द्विषन्तपः इति रूपं भवति द्विषन्तपः इति प्रक्रिया अस्ति एवं प्रक्रियायाः क्रमः भवति द्विषन्तपः इति तत्र प्रक्रियायाः क्रमः राइट एवमेवं तत्र अपरम् उदाहरणमपि अस्ति इतोपि एकमस्ति परन्तपः इत्यपि अस्ति परन्तपः इति यदा परन्तपः इति भवन्तः जानन्ति यदा तत्र भगवद्गीतायाम् इत्यादिषु परन्तपः इति शब्दः प्रयुक्तः अस्ति भवन्तः दृष्टवन्तः स्युः परन्तप इति शब्दः अस्ति परमिति शत्रु परः इति शत्रु शत्रुं तापयति शत्रोः यः शत्रवे संतापं जनयति कष्टं जनयति शत्रवे शत्रुं पराजयति इत्यर्थे तत्र किं भवति परन्तपः इति प्रयोगः यदा तत्र भगवद्गीतायाम् अस्ति कुत्र अस्ति अर्जुनम् उद्दिश्य कृष्णः कथयति खलु तस्य सम्बोधनमस्ति परन्तप इति तत्र इदानीं श्लोकं तु न स्मरामि तत्र पर अं केवलं एतत् पश्यामः अलौकिकविग्रहं पश्यामः पर अम् अनन्तरम् एवं पूर्वोक्तप्रकारेण तापि अनन्तरं खच् प्रत्ययः अ एवं अलौकिकविग्रहः यदा पूर्वं कृतवन्तः तद्वदेव अत्रापि सर्वं करणीयं तर्हि पूर्वप्रकारेण अत्रापि तापि अ इति भवति पुनः तापि अ इति स्थिते उपधा लोपः भवति ने उपधायाः ह्रस्वः भवति नेरनिटीति इ इत्यस्य लोपः भवति तर्हि तप अ इति भवति तप इति भवति पर अं तप पराङ्गस्तप भवति पराङ्गस्तप भवति चेत् पुनः तत्र समासः समासोत्तरं ङस् प्रत्ययस्य लोपः परतप मुमागमः परन्तप इति भवति तावदेव तत्र वक्तव्यमस्ति तत्र एवमस्ति एकः विषयः मध्ये चर्चितः एका चर्चा अस्ति ईषत् लघुचर्चा अस्ति तत्र किमस्ति घट घटीग्रहणात् लिङ्गविशिष्टपरिभाषा अनित्या इति अस्ति तत्र एवमस्ति प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति एका परिभाषा अस्ति यत्र यत्र प्रातिपदिकग्रहणं भवति तत्र सूत्रेषु तत्र लिङ्गविशिष्टस्यापि ग्रहणं भवति इत्युक्ते तस्य पुल्लिङ्गे वा भवतु स्त्रीलिङ्गे वा भवतु सः नियमः एप्लिकबल भवति इति तस्य आशयः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्युक्ते यदा पुल्लिङ्गशब्दः तत्र दत्तः अस्ति सूत्रे तर्हि स्त्रीलिङ्गेपि तत् कार्यं भवति इति तत्र
सूत्रमस्ति, परिभाषा अस्ति, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति। परन्तु प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति अस्ति चेत् तत्र पूर्वम् एकम् उदाहरणं तत्र आगतमस्ति। तत् किमस्ति? घटघटी ग्रहणात्। कुत्र घटघटी ग्रहणं कृतमस्ति? इतः पूर्वं वयं कुत्रापि दृष्टवन्तः खलु? यदा वार्तिकं वर्तते। तत्र अस्ति, कस्मिन् सूत्रे अस्ति? वार्तिकं वर्तते एकं वार्तिकं शक्तिलाङ्गलघटने इति। कस्मिन् सूत्रे वार्तिकम् आगतमेतत्? शक्तिलाङ्गूलाङ्कुशौ इति तत्र आगतं खलु? तत्र एवमस्ति, तत्र शक्तिलाङ्गलाङ्कुशतोमर यष्टि घटघटी धनुषु ग्रहेरुपसङ्ख्यानम् इति वार्तिकम् वयं किञ्चित् पूर्वं पठितवन्तः। हरतेरनुद्यमने अच् इति सूत्रं यदा वयं पठितवन्तः, हरतेरनुद्यमने अच् इति सूत्रं पठितवन्तः, तस्मिन् सूत्रे वार्तिकरूपेण अस्ति शक्तिलाङ्गलाङ्कुशतोमर यष्टि घटघटी धनुषु उपसंख्यानम् इति तत्र वार्तिकमस्ति। तेन वार्तिके, तत्र वार्तिके घटशब्दस्यापि ग्रहणमस्ति, घटी शब्दस्यापि ग्रहणमस्ति। पश्यतु तत्र तत्र एवमस्ति, घट घटी इति पुल्लिङ्गस्यापि प्रयोगः कृतः अस्ति, स्त्रीलिङ्गस्यापि प्रयोगः कृतः अस्ति। अस्तु, एषा एक सन्देशं प्रेषितवती प्रणीता। किमस्ति तत्र? श्लोकम् अहं न स्मृतवान्। क्लैभ्यम् आस्मगमपार्थ नैतत्त्वय्युपपद्यते, क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप इति श्लोकः। तद् मुखेन आगतः श्लोकः तस्मिन् सन्दर्भे। अस्तु नाम तत्र एवमस्ति, घटघटी ग्रहणात् लिङ्गविशिष्ट परिभाषा अनित्या इति। तर्हि अत्र पुल्लिङ्ग घटशब्दस्यापि प्रयोगः कृतः, स्त्रीलिङ्ग घटी शब्दस्यापि प्रयोगः कृतः। यदि एषा परिभाषा, का परिभाषा? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा यदि नित्या परिभाषा अस्ति, यत्र पुल्लिङ्गग्रहणं भवति तत्र स्त्रीलिङ्गग्रहणमपि भवति। परन्तु अत्र पुल्लिङ्गग्रहणं करोति चेत् स्त्रीलिङ्गग्रहणमपि भवति खलु? तर्हि पुनः घट घटी इति पुल्लिङ्गेपि तत्र उक्तमस्ति, स्त्रीलिङ्गेपि किमर्थम् उक्तमस्ति? एकेन कार्यं भवति खलु? पुल्लिङ्ग उच्चारणेन स्त्रीलिङ्गस्यापि ग्रहणं भवति चेत् पुनः पुल्लिङ्गशब्दस्यापि स्त्रीलिङ्गशब्दस्यापि ग्रहणस्य आवश्यकता का? संशयः ज्ञातः स्यात्, प्रश्नः ज्ञातः स्यात्। यदा पुल्लिङ्गग्रहणेन स्त्रीलिङ्गस्यापि ग्रहणं भवति चेत् पुनः पुल्लिङ्गशब्दस्य स्त्रीलिङ्गशब्दस्य च प्रयोगः किमर्थम् इति घट घटी ग्रहणात् किं ज्ञातव्यं? लिङ्गविशिष्टपरिभाषा अनित्या। सा परिभाषा सर्वत्र नित्या नास्ति, कुत्रचित् अनित्या अस्ति। तस्मात् तत्र पुल्लिङ्गस्यापि स्त्रीलिङ्गस्यापि ग्रहणं करणीयम् आपतितम्। कुत्रचित् अस्ति, कुत्रचित् नास्ति। तर्हि भवतां प्रश्नः स्यात्, कुत्र भवति एषा परिभाषा नित्या, कुत्र अनित्या इत्यादिकं यदा भवन्तः परिभाषेन्दुशेखरग्रन्थे वयं पठामः। सः इतोपि उपरितनविषयः। अहं तावत् इदानीं चर्चां न करोमि, केवलम् एतावत् उक्त्वा एतम् अग्रे गच्छामि। इत्युक्ते घट घटी ग्रहणात् लिङ्गविशिष्टपरिभाषा अनित्या इति ज्ञातव्यं। सा परिभाषा अनित्या इत्युक्ते नित्या परिभाषा नास्ति, कुत्रचित् विकल्पः अस्ति तस्य। तेन इह न, कुत्र नास्ति? अत्र पश्यतु, द्विषत् इति पुल्लिङ्गशब्दे अस्ति। द्विषन्तं तापयति इति द्विषन्तपः। परन्तु द्विषतीं तापयति इत्यत्र किं नास्ति? तेन इह न, किं नास्ति? तत्र द्विषत् शब्दस्य द्विषतीम् इति तापयति इत्यर्थे द्विषत्परयोः इति सूत्रेण खच् प्रत्ययः न भवति। द्विषतीं तापयति इत्यर्थे तत्र किं न भवति? स्त्रीलिङ्गे द्विषन्तं तापयति इति पुल्लिङ्गशब्दः, द्विषन्तं तापयति इति पुल्लिङ्गशब्दः, द्विषन्तपः इति तत्र खच् प्रत्ययः भवति। परन्तु स्त्रीलिङ्गे द्विषतीं तापयति
इत्यर्थे तु किं न भवति खच् प्रत्ययः न भवति तत्र किं भवति द्विषतीं तापयति इत्यत्र अलौकिकविग्रहः तत्र भिन्नं भवति द्विषतीं तापयति इत्यत्र किं तत्र द्विषतीत्येव भवति द्विषतीं तापयति द्विषती इति भवति द्वि स्त्रीलिङ्गशब्दः द्विषती इति द्विषती अं तापि तत्र कर्मण्य अण् प्रत्ययः भवति कर्मणि अण् इति तत्र कः प्रत्ययः भवति अण् प्रत्ययः भवति एवं भवति तत्र खच् प्रत्ययः न भवति खच् प्रत्ययः न भवति इति मम कथनस्य आशयः तत्र किं भवति द्विषती अं तापि अण् अण् प्रत्ययः भवति कर्मण्यण् इति अण् प्रत्ययः भवति निलोपः भवति उपपदसमासः भवति तदनन्तरं पुनः द्विषतीतापः इति रूपं भवति द्विषतीतापः इति रूपं भवति तत्र तद् सूत्रे दत्तमस्ति द्विषतीतापः इति तत्र खच् प्रत्ययः न भवति इति तस्य आशयः पश्यतु द्विषतीं तापयति इति द्विषतीतापः इति तर्हि एषः विषयः अपि समाप्तः अग्रिमं सूत्रं वाचि यमो व्रते इति अग्रिमं वाचि यमो व्रते इति तत्र त्रिपदं सूत्रं वाचि यमो व्रते वाचि वाचि यमो व्रते इति सूत्रमस्ति तत्र वाचि इति सप्तम्यन्तं पदं तदनन्तरं यमः इति पञ्चमी एकवचनं यम धातु अनन्तरं व्रते इति सप्तमी एकवचनं व्रते इति तथा व्रते अर्थे गम्यमाने इत्यर्थः व्रते अर्थे गम्यमाने किं भवति वाचं सुबन्त कर्मणि वाच वाक्शब्दे कर्मणि उपपते पश्यतु सूत्रार्थः तत्र वाक्शब्दे उपपते वाक्शब्दे कर्मणि उपपते सर्वं तदेव विषयः स एव विषयः यमेः धातोः यम धातोः तत्र किं भवति खच् प्रत्ययः भवति व्रते गम्यमाने व्रतः इति अर्थः यत्र भवति तत्र यदा तत्र पश्यामः वयम् अनुवृत्ति तु खच् प्रत्ययस्य अनुवृत्तिः अस्ति खच् अनन्तरं कर्मणि अनुपसर्गे सुपि कृत इत्यादि सर्व अनुवृत्ति भवति प्रत्ययः परश्च आद्युदात्तश्च इत्यादिकं भवति तदनन्तरं सूत्रस्य अर्थः अस्ति तत्र किमस्ति वाक्शब्दे कर्मणि उपपदे यमेः धातोः खच् प्रत्ययः भवति व्रते गम्यमाने व्रतार्थः यत्र अस्ति यदा वाचं यमः इत्यादि प्रयोगः अस्ति वाचं यमः इत्युक्ते वाचं यमः इति तत्र एवमस्ति वाचं यमः इत्युक्ते मौनव्रती इत्यर्थः वाचं यमः इति मौनव्रती तत्र वाणी मौनव्रतकारणेन सः वाण्यां तस्य संयमः अस्ति अर्थात् वाणी प्रयोगं न करोति इति संयमः तर्हि तादृशः वाचं यमः इत्युच्यते मौनव्रती इत्यर्थः पुनः वाच कौमुद्यामपि एवमेव अस्ति वाक्शब्दे उपपदे यमेः खच् स्यात् इति अस्ति वाक्शब्दे उपपदे यमेः खच् स्यात् इति पार्श्वे तत्र विवरणम् तावदेव तत्र विवरणमस्ति इदानीं तत्र उपपदसमासः भवति उपपदसमासः भवति चेत् ङस् प्रत्ययस्य लोपः भवति तर्हि यमेः खच् स्यात् व्रते गम्ये वाच यम इति भवति वाच यम इति भवति
इदानीम् अनेन सूत्रेण किं भवति वाचं यम पुरन्तरौ इति सूत्रेण तत्र अम् इति निपात्यते तर्हि किं भवति वा च अम् अनन्तरं यम इति भवति वाच अम् यम मिलित्वा किं भवति वाचं यम इति भवति खलु वाचं यम इति वाचं यम इति भवति वाचं यम इति भवति तत्र वाचयं तत्र भवति वाचं यम इति भवति तत्र मकारस्य अनुस्वारः भवति एवं न भवति वाचं यम इति भवति परसवर्णः तु न भवति अत्र वाचं यम इति भवति इति तत्र भवति तस्मात् सुप्रत्यये ऋत्विसर्गे वाचं यमः इति सिद्धरूपं भवति तत्र वाचं यमः इति सिद्धरूपं भवति वाचं यमः नाम मौनव्रती इत्यर्थः वाचं यमः नाम मौनव्रती इत्यर्थः केवलम् एकं वाक्यम् उक्त्वा समापयामि तत्र व्रते इति किमर्थम् इति अत्र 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 व्रते इति शब्दः किमर्थम् इति अस्ति वाचि यमो व्रते इति उत्तरं तस्य व्रते इति किमर्थं यदा शक्त्या वक्तुं न शक्नोति संयमः नास्ति तस्य वक्तुं सामर्थ्यं नास्ति तस्य अशक्तिकारणेन केनापि रोगेण वा अथवा वक्तुं सामर्थ्यं नास्ति तर्हि वाचं यच्छति सः तु वाचं यमः न भवति सः वाग्यामः भवति कर्मणि अनुभवति तत्र सः वाचं यमः न भवति सः तस्य कृते शब्दः अस्ति वाग्यामः वाच अम यम कर्मणि अण तर्हि तत्र वाग्यामः इति प्रयोगः कस्य कृते यः अशक्त्या वार्तां न करोति तस्य कृते